श्री परमात्मने नमः। श्री विष्णवे नमः। अथ पुरुष सूक्तम्। हरि ओम। सहस्रसे रेखा पुरुषः सहस्राक्षः सहस्रपात स भूमिगुं सर्वतः स्मृत्वा तिष्ठदशाङ्गुलम् पुरुष एवेदगुं सर्वं जद्भूतं जच्च भाव्यम् उतामृतत्वशेषानो जदन्नेनातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयत्पुरुषः पादोषेहा भवत्पुनः ततो विख्वं विक्रामस्सासनानसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यर्चत पश्चात् भूमिमथो पुरः तस्मादज्ञा सर्वहुतः संभृतं प्रखदाज्यम् पशुस्तासक्रे वायव्यानारण्या ग्राम्या सजे तस्मादज्ञा सर्वहुतरिचः सामानि जग्गिरे छन्दागुंस जग्गिरे तस्माद्यजुस्तस्मादजायत तस्मादस्वा अजायन्त जे केचो भयादतः गावोह जग्गिरे तस्मात् जाता अजावयः तं यज्ञं बर्हिः प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिखजश्चजे यत्पुरुषं व्यदधुः कतिधाप्य कल्पयन् मुखं किमस्यासीत् किं बाहु किमूरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य जद्वैश्यः पदभ्याङ्गुं शूद्रो अजायत चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्रान्द्वायुश्च प्राणस्य मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शीष्णोर्द्यौः समवर्तत पदभ्यां भूमिर्दिशः श्रोत्रा तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तोषासीदाज्यं ग्रीष्म इध्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा जदज्ञन्तन्वानान् अवधनन् पुरुषं पशुं जदनेन जदनमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्नो ते हनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः। ओम श्री परमात्मने नमः। ओम श्री विष्णवे नमः।